योगिना ध्यायन्ते नित्या तं ब्रह्मास्तं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मा गोद्भवस्वर गणादिमूढमच्छार्य वर्णारेः सदनन्तरम् अनुस्वारपरदरः अद्यन्तरविदा तारेण रुद्धं येन स्वमनस्वरोहं गगारपूर्वरोहम् अकारो मध्यमरोहम् अनुस्वारस्यान्त्यरोहम् व्यञ्जनोत्तररोहम् नादसन्धानम् सगम्यदा सन्देः शेषा गणेशविद्या गणकऋषिः निजद्गायत्री छन्दः श्रीमहागणपतिर्देवत ॐ गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् एकदन्तं रुद्रं वाग्वं गुणगारिणं कदञ्जवरदं मध्ये विभ्रां मोषिकर्मज रक्तं लम्बोधरं शोर्वगं रक्तवासनं रक्तगन्धानुलिप्ताङ्गं रक्तवर्षैरवोजित भक्तानुकम्बिनं देवं जगत्कारणनमक्षरा आविर्भूतं जलस्यादो प्रकृतेः पुरुषा परम् एवं ध्यायति यो नित्यं स योगी योगिनामन्वरः नमोराध्वदह्ये नमः गणपतये नमः भगवते नमस्ते संबोधराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः एतदन्तवशीर्षं यो नेते सब्रह्मबोधाय कल्पते सदर्वविज्ञेनवाभ्यते सदर्वविद्भवते तदर्वविद्भवते यगेवं वेद नित्यपरिषद भद्रं कर्णे विष्णुयामुदेवाः भद्रं वक्षेमाक्षुद्यरद्दा ईरङ्गेः त्वश्रवां सस्तनोभिः विरेमदेवशिरं विरायुः स्वस्ति न इन्द्रो रुद्रश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नास्ताक्षो अरिष्टनेभिः स्वस्ति स्वस्ति बृहस्पतिर्ददातु ॐ शान्ति शान्ति शान्तिः तच्चम्यो रामुगे मये गातुं व्यग्नाय गातुं व्यग्नपतये दैवे स्वस्तिरस्तु नः सत्तिर्मानुषेभ्यः वाग्वन्निरावृतं तन्नाष्टद्विपदे तन्नष्टद्पदे ॐ शान्ति शान्ति शान्तिः सहस्रशीर्षा पुरुषः सहस्राक्षाय सहस्रपाद सहोऽहं विश्वतो भृत्वा अष्टदिक्ष्वाङ्गुलं पुरुष एवेदकं सर्वं यज्ञोतं यज्ञभव्यम् उदातक्षेशानः यदन्येदाजिरोरते एता महिमान् भवते नारायणं माजेयं विश्वार्थं विश्वशम्भुवं विश्वं नारायणं वरवं तत्त्वं वात्मनारायणः परा नारायणो गङ्गा इङ्गक्षरं विश्वदेश्व सूर्य अजायते नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ईशान्यः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपते ब्रह्मणाधिपते ब्रह्मा शिवो मे अस्य सदा शिवाम् ॐ नमो भगवते रुद्राय नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालिकालाय कालाद्रिरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदा शिवाय श्रीमन्महादेवाय नमः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकबन्धना मृत्योर्मुक्तिं यमामृतात् मृत्युञ्जयाय रुद्राय नीलकण्ठाय शम्भवे अमृतेशाय शर्वाय महादेवाय ते नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके
शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् आंजनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमः प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नो षण्मुखः प्रचोदयात् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्योर्मृत्युं नमाम्यहम् ॐ श्रीं क्लीं ग्लीं ग्रीं ॐ शरवण शरवण भव ॐ श्री महासुब्रह्मण्येश्वर सकल श्री सर्परूपाय ओम नमो भगवते वासुकीय ओम श्री महादेव रूपाय महाकाल चक्र स्वरूपाय महादुर्गे देवता सप्ता मातृका नवदुर्गा देवता एलागीकः महाज्ञान रूपः सर्व पापाग्नेय कालदेवता महाभैरव महादेवता परिपूर्णता अनरक्षक सर्वनाग्न निवारणार्थाय ओम श्री महाचंद्रमौळेश्वर श्री महाकाल भैरेश्वर महासहोदरी माळम्म देवतादि परिपूर्णता अंगध्वज कुजदोषता लग्नदोष महाबल देवदेवता परिपूर्णता सकल महानंदीश्वर स्वामी तन्नो रुद्रप्रयोर्ह्यः तच्छय्योरारुणीमहे गातुं यज्ञाय गातुं यज्ञवदये दैवेः स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः ओद्वन्दिगार्वेषय षण्णात्तद्दिवदेः षण्शतस्पदे ॐ शान्ति शान्ति शान्तिः तच्छय्योरारुणीमहे गातुं यज्ञाय गातुं यज्ञवदये दैवेः स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः ओद्वन्दिगार्वेषयं षण्णात्तद्दिवदेः षण्शतस्पदे ॐ शान्ति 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 चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो भवावः तां जातवेदो लक्ष्मीमनवधामिने यस्यां हिरण्मयं मुञ्जेयं कामपुरुषाणहम् अश्वपूर्णां रथमस्यामि हस्तिनाथ प्रमोदिने श्रियं देवीमुपक्वये श्रीमादेवी जुषदा काम सोऽस्मिता वीरण्यप्राकारां हांसां ज्वलन्तीं दृप्तां दर्पयन्ते पद्मे स्थितां पद्मवर्णां तामिवावक्वये श्रियं चन्द्रां प्रभासां यतदा ज्वलन्तीं वैरोचनीं कर्मफले यजुष्टाः दुर्गां देवीं शरणमहं प्रपद्ये सुदरसिदरे नमः सज्जायातं प्रवज्यामि सच्चोजाताय वै नमो नमः भवे भवेनात्ये भवे भवस्वरान्मनाय नमः वामदेवाय नमः ज्येष्ठाय नमः
श्रेष्ठाय नमः रुद्राय नमः कालाय नमः कालविकरणाय नमः बलविकरणाय नमो बलाय नमो बलप्रवणाय नमः सर्वभूतमतनाय नमः मनाय नमः अघोरेभ्यो घोरघोरेभ्यो सर्वेभ्यो सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः रुद्राय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् सर्वविद्यानामीश्वरः सर्व